इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणः अध्यक्षतायां ह्यः नवदिल्ल्यां जम्मू कश्मीरस्य समेषामपि राजनीतिक दलानां नेतृणाम् उपवेशनम्। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् क्रीडकानां क्रीडा परम्पराणां प्रौद्योगिकी प्रविधीनां च मेलनमस्ति आवश्यकम्। मोदिना अन्तर्जालीय माध्यमेन ऐषमः टॉयकेथॉन मेलनस्य प्रतिभागिभिः साकं वार्ता कृता। अशेषेऽपि देशे अधुना यावत् 30 कोट्यधिकानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति, अथ च स्वस्थतामितिः समभिवर्ध्य 96.61% संजाता। अपि च सूचना प्रसारण मन्त्री प्रकाश जावडेकरः प्रसन्नतां प्राकाशयत् यत् लोकसेवा प्रसारकयोः आकाशवाणी दूरदर्शनयोः वार्ताः भारते श्रेष्ठ वार्तात्वेन जनमनस्सु विराजन्ते। प्रियाः श्रोतारः, समस्ते अपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थयन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानता नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयं नूनमेव परिपालयन्तु। मुखनासिकावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः राष्ट्रिय राजधान्यां दिल्ल्यां जम्मू कश्मीरस्य सर्वैः राजनीतिक दलैः साकं समायोजितस्य उपवेशनस्य अध्यक्षता विहिता। उपवेशने गुपकार संयुतेः सदस्याः नेशनल कांग्रेस पीपल्स डेमोक्रेटिक पार्टी सहितानां जम्मू कश्मीरस्य विभिन्न राजनीतिक दलानां 14 नेतारः भागं गृहीतवन्तः। अस्य शताब्दस्य 19वें वर्षे पञ्चमी दिनांके जम्मू कश्मीरतः संविधानस्य 70+300 संख्याकस्य अनुच्छेदस्य अपसारणानन्तरं तत्रत्य राजनीतिक दलैः साकं प्रधानमन्त्रिणः अयम् आद्यः संवादः आसीत्। अत्रान्तरे निर्वाचनायोगेन केन्द्र शासित प्रदेशस्य 90 विधानसभा निर्वाचन क्षेत्राणां परिसीमन विषये जम्मू कश्मीरस्य प्रतिनिधिभिः उपायुक्तैः च साकं अन्तर्जालीय माध्यमेन विचार विमर्शः कृतः। प्रधानमन्त्रिणा नरेन्द्र मोदिना स्पष्टीकृतं यत् जम्मू कश्मीरे परिसीमन प्रक्रियाः समापनीयाः, अनन्तरं तत्र विधानसभा निर्वाचनानि सम्पत्स्य एकं निर्वाचित प्रशासनं विरचयितुं मार्गः प्रशस्तो भवेत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् क्रीडनकानां क्रीडायाश्च परम्परा प्रौद्योगिक्याश्च विशेष संयोगः वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् परम्परा प्रौद्योगिकी च आत्मनिर्भर भारतस्य शक्तिः वर्तते। तेनोक्तं यत् क्रीडानां क्रीडनकानां च क्षेत्रे देशस्य क्षमता निरन्तरं वर्धते। प्रधानमन्त्रिणा ह्यः टॉयकेथॉन इत्यस्य प्रतिभागिभिः सह वार्ता कृता। टॉयकेथॉन इत्यस्य आरम्भः भारतीय मूल्येषु आधारितानां नूतन क्रीडनकानां विनिर्माणस्य उद्देश्येन कृतः आसीत्। केन्द्रीय शिक्षा मन्त्रिणा रमेश पोखरियाल निशंकेन केन्द्रीय माध्यमिक शिक्षा बोर्ड इति मण्डलस्य परीक्षायाः मूल्यांकन संबंधी प्रश्नेषु चर्चा करणार्थं छात्रैः साकं अद्य वार्ताः विधास्यन्ति। देशे विगते अहोरात्रे 89,64,00,000 कोरोना प्रतिरोधी सूच्यौषधानि प्रदत्तानि। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानान्तर्गतम् अधुना यावत् 16,30,00,000,000+ सूच्यौषधानि प्रदत्तानि। स्वास्थ्य मन्त्रालयेन कथितं यत् देशे 24 होरासु प्रायः 45,000 नूतन प्रकरणानि पञ्जीकृतानि। देशे स्वस्थतामितिः समभिवर्ध्य 96.61% संजाता। इति वार्ताः।